सम्प्राप्तो मथुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहिताशनः सखिजनैः यातः पुरीमीक्षितुम् प्रापो राजपथं चिरश्रुतिधृतव्यालोककौतूहलस्त्रीपुंसोऽद्यदगण्य पुण्यनिगलैः आकृष्यमाणोऽनु किम् त्वत्पादद्युतिवत् सरागसुभगाः त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोलाभवद्दृष्टिवत् हारिण्यस्त्वद्दुरस्थलीवदयिते मन्दस्मितप्रौढिवत् नैर्मल्योल्लसिताः कचौखरुचिवत् राजत्कलापाश्रिताः तासामाकलयन्नपाङ्गवलनैः मोदं प्रहर्षाद्भुतव्यालोलेषु जनेषु तत्र रजगं कञ्चित्पडीं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सद्यस्तस्य करेण शीर्षमहृताः सोऽप्यापपुण्यां गतिम् भूयो वायकमेकमायतमतिं तोषेण वेषोचितं दाश्वांसं स्वपदं निनेथ सुकृतं को वेद जीवात्मना मालाभिस्तवगैस्तवैरपि पुनर्मालाकृता मानितो भक्तिं तेन वृतां दिदेशितपरां लक्ष्मीं च लक्ष्मीपते कुब्जाम् अब्जविलोचनां पति पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्ग रागमददाः तस्या महान्दं हृदि चित्तस्तामृजुतामदप्रथयितुं गात्रेति तस्या स्फुटं गृह्णन् मञ्जुकरेण तामुदनयः तावज्जगल्सुन्दरी तावन्निश्चितवैभवास्तव विभो नाट्यान्तपापा जनाः यत्किञ्चित् ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकम् गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः नातिष्ठं बदहायतोऽद्य विपुलाम् आर्तिं व्रजामि प्रभो एष्यामीति विमुक्तयापि भगवन् आलेपदात्र्यातया दूरात् कातरया निरीक्षितगतिः त्वं प्राविशो गोपुरम् आघोषानुमिदत्वदागम महाहर्षोललद्देवकी वक्षोज प्रगलत्पयोरसमिषात् त्वत्कीर्तिरन्तर्गता आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसानुपुरुषैः दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितं वरधनुर्मामेति वादात् पुरः प्रागृह्णा समरोपयः किल समाक्राक्षीरभाङ्क्षीरपि श्वः कंसक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः चाबध्वंस महाध्वनिस्तव विभो देवानरो माञ्जयत् कंसस्यापि च वेपतुस्तदुदितः कोदण्डगण्डद्वयी चण्डाभ्याहत रक्षिपूरुषरवैः उत्कूलितो भूत्त्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्बदं प्रविचरन् सायं गतो वाडिकाम् श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन् आनन्दन्नवतारकार्यघटनात् वादेश संरक्ष माम्। सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्द गोविन्द।